ओम देवस्ता सविता तथा प्रसविष्टेनोः वायुभ्यां पुष्पहस्ताभ्यां नवनीता समुत्पन्नं सर्वसन्तोषकारकं वृत्ततुभ्यं प्रदस्यानार्थं प्रतिगृहीतामि एतद् विश्वकर्मणे देवेभ्यो नमः। एषः घृतेन स्नानीयं समर्पयामि, घृतेन स्नानं समर्पयामि। ओम् आपहिष्टोः मद्भूतानि ऊर्जेत धातनमहिरणाय चक्षुषव शिवतमो रसस्यः गाजयते दानः ऊषातिरिवि मातरः तस्मा अरङ्गनमोः यस्य ख्यायोजिन्नतः आपोजन तथा च नः इति स्नानान्ते सुधदकं स्नानीयं समर्पयामि। त्वं तरुपुष्पा समुद्भोगं सुस्वादु मधुरं मधु तेजपुष्टिकरं दिव्यं सनतं प्रतिगृहतां मधुमधुवातारुतायते मधुकरन्ते सिन्धव महादिन्नो सन्तोषदे मधुमधुपार्थिवमरजः। त्वं पूर्वश्वः विश्वकर्मणे देवेभ्यो नमः। एषः मधुस्नानं समर्पयामि, इक्षुरसमद्भूता शर्करा पुष्टिदाकारिका मालापहारिका दिव्यं सनतं प्रतिगृहतम् एतद् विश्वकर्मणे देवेभ्यो नमः। एतद् इक्षुरसेन स्नानीयं समर्पयामि। अङ्गुर्भुवस्वः सर्वितोर्वरेण्यं भर्गदेवस्य धीमहि धियो यो नः प्रचोदयात्। पात्रिके धरो, हरे रखिदो। ओम शुद्ध बाळ सर्वे शुद्ध बाळो मणि बाळस्य आचिन्न श्वेत सुताख्य ऋणहस्तये रुद्राय पशुपतये कर्णा मया अभिलिप्ता रुद्रतमा रूपमाद्यन्याः इति शर्करा बभूषाधिके सौम्य लोक लज्जा निवारणे मया पपादिने वाससे प्रतिगृहताम् विश्वकर्मणे देवेभ्यः। वस्त्रं च समर्पयामि, वस्त्रान्ते आचमनीयं पैंट के तले पकेदम् वस्त्रान्ते आचमनीयं जलं च समर्पयामि।